श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे पञ्चदशोत्तरशततमः सर्गः। विभीषणपट्टाभिषेकः। ते रावणवधं दृष्ट्वा देवगन्धर्वदानवाः जग्मुः स्वैर्विमानैस्ते कथयन्तः शुभाः कथाः। रावणस्य वधं घोरं राघवस्य पराक्रमं सुयुद्धं वानराणां च सुग्रीवस्य च मन्त्रितम् अनुरागं च वीर्यं च सौमित्रेर्लक्ष्मणस्य च पतिव्रतात्वं सीतायाः हनूमतिपराक्रमम् कथयन्तो महाभागाः जग्मुः हृष्टा यथागतम्। राघवस्तु रथं दिव्यम् इन्द्रदत्तं शिखिप्रभम् अनुज्ञाय महाभागः मातलिं प्रत्यपूजयत्। राघवेणाभ्यनुज्ञातः मातलिः शक्रसारथिः दिव्यं तं रथमास्थाय दिवमेवारुरोहसः। तस्मिंस्तु दिवमारूढे सुरसारथिसत्तमे राघवः परमप्रीतः सुग्रीवं परिषस्वजे। परिष्वज्य च सुग्रीवं लक्ष्मणेन प्रचोदितः पूज्यमानो हरिश्रेष्ठैः आजगामबलालयम्। अब्रवीच्च तदा रामः समीपपरिवर्तिनं सौमित्रिं सत्यसम्पन्नं लक्ष्मणं दीप्ततेजसम्। विभीषणमिमं सौम्य लङ्कायाम् अभिषेचय अनुरक्तं च भक्तं च मम चैवोपकारिणम्। येष मे परमः कामः यदीमं रावणानुजं लङ्कायां सौम्य पश्येयम् अभिषिक्तं विभीषणम्। एवमुक्तस्तु सौमित्रिः राघवेण महात्मना तथेत्युक्त्वा तु संहृष्टः सौवर्णं घटमाददे। तं घटं वानरेन्द्राणां हस्ते दत्त्वा मनोजवान् आदिदेशमहासत्त्वान् समुद्रसलिलानये। इति शीघ्रं ततो गत्वा वानरास्ते महाबलाः आगतास्तज्जलं गृह्य समुद्राद्वानरोत्तमाः। ततस्त्वेकं घटं गृह्य संस्थाप्य परमासने घटेन तेन सौमित्रिः अभ्यषिञ्चद्विभीषणम्। लङ्कायां रक्षसां मध्ये राजानं रामशासनात् विधिना मन्त्रदृष्टेन सुहृद्गणसमावृतम्। अभ्यषिञ्चत् स धर्मात्मा शुद्धात्मानं विभीषणम्। तस्यामात्या जहृषिरे भक्ता ये चास्य राक्षसाः
दृष्ट्वाभिषिक्तं लङ्कायां राक्षसेन्द्रं विभीषणम् स तद्राज्यं महत्प्राप्य रामदत्तं विभीषणः प्रकृतिः सान्त्वयित्वा च ततो रामम् उपागमत् अक्षतान् मोदकान् लाजान् दिव्याः सुमनसस्तदा आजह्रुः अथ संहृष्टाः पौरास्तस्मै निशाचराः स तान् गृहीत्वा दुर्धर्षः राघवाय न्यवेदयत् मङ्गल्यं मङ्गलं सर्वं लक्ष्मणाय च वीर्यवान् कृतकार्यं समृद्धार्थं दृष्ट्वा रामो विभीषणं प्रतिजग्राह तत्सर्वं तस्यैव प्रियकाम्यया ततः शैलोपमं वीरं प्राञ्जलिं पार्श्वतः स्थितम् अब्रवीद्राघवो वाक्यं हनुमन्तं प्लवङ्गमम् अनुमान्य महाराजम् इमं सौम्य विभीषणं गच्छ सौम्य पुरीं लङ्काम् अनुज्ञाप्य यथाविधि प्रविश्य रावणगृहं विजयेनाभिनन्द्य च वैदेह्यै मां कुशलिनं ससुग्रीवं सलक्ष्मणम् आचक्ष्व जयतां श्रेष्ठ रावणं च मया हतम् प्रियमेतदुदाहृत्य मैथिल्यास्त्वं हरीश्वर प्रतिगृह्य च सन्देशम् उपावर्तितुमर्हसि इति आर्षे श्रीमद्रामायणे वाल्मीकीये आदिकाव्ये युद्धकाण्डे 15शततमः सर्गः।